तन्मे मनः शिव संकल्पमस्तु। अयि भो प्रियांसश्छात्राः युवानः सामाजिकाः, अद्य व्याख्यानस्य विषयः वर्तते वेद परिचयः तद्वैशिष्ट्यं च। अयि भो प्रियांसश्छात्राः, अस्मिन् व्याख्यानसत्रे अत्र भवतां सर्वेषां छात्राणां यूनां च हार्दं स्वागतं वर्तते। वेद परिचय प्रसंगे एतद् अवधेयमस्ति यत् प्रयोजनम् उद्दिश्यैव कश्चित् जनः स्वकर्मणि प्रवर्तते। अतएव सामान्यः कश्चिदपि छात्रः प्रयोजनम् उद्दिश्यैव स्वाध्ययन कर्मणि प्रवर्तते। तस्मात् कारणात् वेदस्य अध्ययन प्रवृत्तेः पूर्वं वेद विषयस्य सम्यक् ज्ञानं सम्यक् परिचयः यावत् पर्यन्तं कस्यचित् वस्तुनः परिचयः न भविष्यति अथवा कस्यचित् विषयस्य परिचयो न भविष्यति तावत् पर्यन्तं तद् अंतर्गत वैशिष्ट्यम् आविर्भूतं न भवितुम् अर्हति। अतएव सर्वप्रथमं तद् अध्ययनीय विषयस्य परिचयः कश्चित् आवश्यकः वर्तते। तस्मात् कारणात् वेदस्य अध्ययन प्रवृत्तेः पूर्वं वेद विषयस्य सम्यक् परिचयः आवश्यकोऽस्ति। यतो हि सर्वं वैदिक साहित्य स्वरूपं ज्ञात्वा एव छात्राः अग्रिमां योजनां निर्धारयिष्यन्ति। अत्रोच्यते अस्मिन् प्रसंगे यत् विश्वस्मिन् पौरुषेयम् अपौरुषेयं च द्विविधं साहित्यम् उपलभ्यते। पुरुषेण रचितं पौरुषेयं साहित्यं भवति, स्वयमेव आविर्भूतं च साहित्यम् अपौरुषेयं साहित्यम् इति उच्यते। वैदिकं साहित्यं स्वयमेव आविर्भूतं नित्यम् अपौरुषेयं च साहित्यम् अस्ति। अस्य कदापि नाशो न भवति। युग परिवर्तन काले अस्य वेदस्य स्वरूपम् अत्यन्तमेव सूक्ष्मं भवत् ब्रह्मांडे क्वचित् तिष्ठति। यदा युगारंभे वेदद्रष्टारः ऋषयो जायन्ते तदा ते स्वतपोभिः तं वैदिक साहित्यं प्राप्नुवन्ति। भारतीय संस्कृतेः अनुसारं तु वेदादेव संसारोत्पत्तिः संसारस्य च संचालनं भवति। उक्तं यथा यस्य निःश्वसितं वेद यो वेदेभ्योऽखिलं जगत् निर्ममे तमहं वन्दे विद्यातीर्थमहेश्वरम्। तथा चाह काश्मीरस्य आनंदपुर वास्तव्यः माध्यन्दिन संहितायाः भाष्यकारः उभटः पूर्वस्मिन् विशिष्ट कर्म जनित स्मृति संस्कार संतानानुच्छित्ति धर्माणः सुप्त प्रबुद्ध न्यायेन हिरण्यगर्भ प्रभृतयः कल्पादौ सह विद्यया अभिव्यज्यमानाः स्मरतारो द्रष्टारश्च ऋषय उच्यन्ते। सोऽयं हिरण्यगर्भ परंपरया अभिव्यक्तो नित्यो वेदः। अनेन प्रकारेण वेदस्य विश्व साहित्ये महत्वपूर्णं स्थानम् अस्ति इति सूच्यते। अस्य वैदिक साहित्यस्य अतिप्राचीनत्वात् विश्वस्तरीय साहित्याच्च विश्वरिक्थरूपेण यूनेस्को इति विश्व संस्थानेन समुद्घोषितमस्ति। यस्य तात्पर्यं भवति यदस्य रक्षणं सर्वथा विधेयमिति। तथा चास्य साहित्यस्य रक्षणं निरन्तरम् एव अध्ययनेनैव भवितुम् अर्हति इति वेदाध्ययनम् अस्माभिः कर्तव्यम्। इदानीं कः वेद शब्दः, कः स्वाभाविकः अर्थः, कः विशेषस्य अर्थः,
अस्मिन् संदर्भे किंचित मया प्रोच्यते। कस्यचिदपि विशिष्ट पदस्य अर्थावगमनं माध्यमद्वयेन भवति, शब्दव्युत्पत्त्या रूढार्थ प्रतिपत्त्या च। अत्र योगाद रूढिर्बलीयसीति सिद्धान्तानुसारं वेद शब्दः ऋग्वेद यजुर्वेद सामवेद अथर्ववेदानाम् अभिधायको भवति। अस्यार्थ घटित वेदानां ज्ञानं भारतस्य सामान्य जनेषु पूर्वतः संस्कार रूपेण दृश्यते। न केवलं शिक्षित अशिक्षित पुरुषेष्वेव प्रत्युत स्त्रीष्वपि वेदं प्रति पूजा भावो दृश्यते। अस्य प्रमाणीकरणं यज्ञोपवीतादि संस्कारावसरे ताभिः गीयमानासु गीतिषु वेद शब्दस्य उच्चारण श्रवणेन भवति। अनेन विधिना वैदिक कर्मकांड माध्यमेन अस्य वैदिक साहित्यस्य समाजे प्रसारो दृश्यते। अन्यश्च व्युत्पत्तिजन्यः अर्थः अत्र निरूप्यते। विद धातोः सिद्धावस्थायां घय प्रत्ययस्य योगेन सुबन्तं पदं वेदः इति निर्मीयते, यस्य अर्थो भवति ज्ञानम्। अतः ज्ञान सामान्यं ज्ञान विशेषश्च इति वेद शब्दस्य अर्थौ भवतः। ज्ञान सामान्यवाचकः वेदः सर्वेषां लौकिकानाम् अलौकिकानां विषयाणां ज्ञान साधनं भवति। विशेष ज्ञान रूपेण च आदि भौतिक आदि दैविक आध्यात्मिक ज्ञानानां सूचको मन्यते वेद शब्दः। अस्मिन्नेव अर्थे दार्शनिक तत्त्वानां ज्ञानमपि निहितं मन्यते। अस्मादेव कारणात् आपस्तम्भादिभिः प्राचीनैः ऋषिभिः भाष्यकारैश्च वेदस्य विभिन्नाः परिभाषाः परिकल्पिताः सन्ति। तासु परिभाषासु मन्त्रब्राह्मणयोर्वेदनामधेयम् अपौरुषेयं वाक्यं वेदः, इष्टप्राप्ति अनिष्ट परिहारयोः अलौकिकं वाक्यं यो वेदयति वा बोधयति स वेदः इति लोके श्रोश्रूयन्ते। स्वामी दयानंद सरस्वती जी महोदयस्य कर्पात्री जी महोदयस्य च वेदस्य परिभाषा व्यापक भाव भरिता अस्ति, यस्य आधारः वर्तते सत्तायां विद्यते ज्ञाने वेति विन्ते विचारणे विन्दति विन्दते प्राप्तौ श्यन् लुक श्नम् शेषविदं क्रमात् इति व्युत्पत्ति जन्य अर्थः। अथवा एतैः धातुभिः निर्मीयमाणः वेद शब्दः एवं अंतर्गर्भितः ज अर्थः व्यापकः वर्तते, तस्यैव स्फुरणम् उभाभ्यां विद्वद्भ्यां कृतं वर्तते। अत्र भावोऽयमस्ति यत् पुरुषार्थ चतुष्टयस्य ज्ञानं येन भवति स एव वेदः। विद्यन्ते ज्ञायन्ते लभ्यन्ते एभिर्धर्मादि पुरुषार्था इति वेदाः। विष्णुमित्रः ऋक् प्रातिशाख्यस्य टीकायां लिखति, यथा वयं जानीमः यत् अस्माकं भारतीया संस्कृतिः वेद भावना प्रधाना मन्यते, वेदोक्त मानव मूल्यस्य या भावना सा परंपरया भारतीय समाजे व्याप्ता अस्ति, सा भावना एव पुरुषार्थ चतुष्टय रूपेण अस्माकं समक्षं प्रयोगदशायां तिष्ठति। तेषु चतुर्षु पुरुषार्थेषु धर्मः प्रथमः पुरुषार्थः, स च धर्मः क्रियाशुद्धेः व्यवहारशुद्धेश्च कारको मन्यते, यस्य प्रारंभो भवति वेदाध्ययनेनैव। अतः भारतीय धर्म विचारः ज्ञान प्रधानः विवेक प्रधानः शिक्षा प्रधानश्च मन्यते। अतएव पुरुषार्थ चतुष्टयारंभ एव धर्म शब्दः प्राप्यते। जैमिनी न्यायमाला विस्तरे अस्यैव भावस्य प्रपंचो विहितोऽस्ति स्वाध्याय विधेः विश्लेषणे। तस्मादेतत् सिद्ध्यति यत् भारतीय शिक्षण पद्धतौ वेदाध्ययनस्य
महत्त्वं पूर्वतः एव स्थितमस्ति संस्कार रूपेण। एतत् अत्र अवधेयमस्ति यत् यत्र सर्वं विश्वसाहित्यं लौकिक विषयमेव विश्लिष्य प्रायशो हि कृतकार्यं भवति, तत्र वेदः लौकिकेन विषयेण सह अलौकिकमपि वस्तु विषयीकरोति। अतएव आह प्रत्यक्षेणानुमित्या वा यस्तु उपायो न बुध्यते एनं विदन्ति वेदेन तस्माद् वेदस्य वेदता। उदाहरणं वर्षा कामनया यदि यत् कञ्चित् यज्ञं कुर्मश्चेत् वैदिकं यज्ञ कर्म लौकिकमिष्ट साधनं मन्यते। यदा अग्निष्टोमेन स्वर्गकामो यजेत इति विध्यनुसारं स्वर्गप्राप्ति कामनया सोमयागं विधास्यामश्चेत् तद्भवति अलौकिक फलप्राप्तौ यज्ञस्य साधनता। एतत् सर्वं शास्त्रं परिशील्यैव केचन पाश्चात्य विद्वांसोऽपि वेदस्य विषये स्वविचारान् उपस्थापयन्ति। यथा कथयति मैकडोनल्ड महोदयः, Veda primarily signifying knowledge from with to know designates sacred lore as a branch of literature. Morris Winter-Nitzah कथयति, the word Veda means knowledge and then the knowledge par excellence. अतः लौकिक विषयान् सर्वान् स्वकीये ज्ञानात्मक स्वरूपे भगवान वेदः आत्मनि धत्ते। यतो हि ज्ञानपूर्विका एव मानवस्य क्रियायां प्रवृत्तिर्भवति। उक्तं यथा ज्ञानाधीना इच्छाधीना क्रिया सर्वा क्रियाजन्यं फलमुच्यते। अतएव उच्यते व्यापारः फलवान् भवति इति। तस्मादेतत् उच्यते वेदः स्वयमेव ज्ञानरूपं भवत् ज्ञान साधनमपि भवति। व्यावहारिक दृष्ट्या उच्यते यद् वेदाध्ययनेनैव मानव हृदये यत् सूक्ष्म ज्योतिः निहितं भवति आध्यात्मिकं तत् प्रतिभा रूपेण प्रस्फुटति। अतः वैदिकाध्ययन साधने न लौकिक संस्कृतमपि पुष्टं भवति जनस्य। तन्माध्यमेन च अन्येषामपि आधुनिक ज्ञान विज्ञान विषयाणाम् अध्ययने सौविध्यम् उपजायते। एष वेद शब्दः ऋग्वेदादिवाचकः आद्युदात्तः अन्तुदात्तश्च वेद शब्दः कुसुमुष्ट्यादयः यज्ञ संभारवाचकः उक्तं यथा वेदं कृत्वा वेदिं करोति इति। यथा आह कृपात्रिजी महोदयः आद्युदात्तः शब्दराशिर्बोधकः अपरश्च अन्तोदात्तः कुसुमुष्ट्यादिर्बोधकः। इदानीं वेद विभाजन संदर्भे किंचित् मया उच्यते। शास्त्रेषु उपस्थित प्रमाणेन एतत् सिद्ध्यति यत् पूर्वं तु एक एव वेदः ऋगादि समेकित रूपेण आसीत्। यतो हि सत्ययुगे त्रेतायुगे द्वापर युगस्य पूर्वकालं यावच्च जनाः प्रायशः समेकितस्य वेदस्य ग्रहण धारणयोः तपोबलात् क्षमा आसन्। अतएव विभाजनस्य आवश्यकता नासीत्। परन्तु कालान्तरे तत्र मानव प्रज्ञायां ह्रासो भविष्यतीति दिव्य दृष्ट्या अवकलय्य ऋगादिवेदाः व्यासेन चतुर्धा विभक्ता जाताः। एतन् मन्यते यत् विभाजनमेतत् वेदस्य कलियुगार्थमेव प्रवर्तते। अतएव आह मनुः युगान्तेऽन्तर्हितां वेदान् सेतिहासान् महर्षयः लेभिरे तपसा पूर्व मनुज्ञाता स्वयंभुवा। अतः द्वापर युगान्ते एतत् वेद विभाजनं सम्पन्नम्। यद्यपि शास्त्रेषु वेद विभाजनमाश्रित्य विविधानि मतानि उपलभ्यन्ते, परन्तु लोके वेदत्रय्याः वेदचतुष्टयस्य च एव प्रसिद्धिरस्ति। अत्र एतत् स्पष्टीकरणीयम् अस्ति यत् वेद विभाजनस्य आधारोऽस्ति भाषास्तरः
वेद विषय विवेचनञ्च वेद विभाजन कर्ता मन्यते वेदव्यासः यद्यपि पुराण विश्लेषणेन ज्ञायते यदि अनेके व्यासाः संबभूवुः तेषु कृष्णद्वैपायन व्यासो बभूव कर्ता द्वापर युगान्तकालिकस्य वेद विभाजनस्य वेदत्रयी यदुच्यते तत्र तु ऋग् यजुः साम्नामेव विशेष स्वरूपाधारेण पृथक् पृथक् गणना भवति उक्तं यथा यत्र अर्थवशेन पादव्यवस्था सा ऋग्वेदो वा भवति गीतिषु सामाख्या ऋच्यध्यूढं साम गीयते इति परिभाषया अर्थात निश्चितासु ऋक्षु षड्जाति गीति स्वराधारेण यत्र गायनं विधीयते स सामवेदः भवति तदतिरिच्य गद्यात्मकं यजुः इति परिभाषया यजुर्वेदस्य स्वरूपं निर्धार्यते अस्यैव अपरा परिभाषा शेषे यजुः शब्दः इत्यस्ति अस्य अर्थो भवति यत् ऋग्वेदस्य सामवेदस्य स्वरूपम् उक्त्वा यद् अवशिष्यते गद्यात्मकं रूपं तद् भवति यजुषः स्वरूपम् एतद् आधारेणैव केचन पाश्चात्य विद्वांसः ऋग्यजुः साम अथर्ववेदानां विषये वर्णनं कुर्वन्ति स्वकीये ग्रन्थेषु परन्तु अत्र वेदत्रय्याः विभाजने विशेष वैदिक मंत्रोच्चारणमेव कारणमस्ति इति अहं मन्ये वेदचतुष्टय स्वरूप कल्पनायां वेदस्य विशेषाध्ययनाध्यापनाभ्यां सह प्रतिपादित विशेष विषया अपि हेतवः सन्ति वेदचतुष्टयात्मकं वेद विभाजनम् एव अद्य वैज्ञानिकं विभाजनं मन्यते विद्वत् समाजे आचार्य कृष्ण द्वैपायनो व्यासः ऋग्वेदस्य उपदेशं पैलाय कृतवान् यजुर्वेदस्य वैशम्पायनाय कृतवान् सामवेदस्य उपदेशं जैमिनये अथर्ववेदस्य च उपदेशं सुमन्तवे कृतवान् उक्तं यथा वेददाध्यज्य संतत्यै वेदमेकं चतुर्विधं ऋग्यजुः सामाथर्वाख्या वेदाश्चत्वार उद्धृताः इतिहास पुराणञ्च पंचमो वेद उच्यते तत्र वेदधरः पैलः सामगो जैमिनिः कविः वैशम्पायन एवैको निष्णातो यजुषामुत अथर्वाङ्गिरसामासीत् सुमन्तुर्दारुणो मुनिः इतिहास पुराणानां पिता मे रोमहर्षणः त एव ऋषयो वेदं स्वं स्वं व्यस्यन् अनेकधा शिष्यैः प्रशिष्यैस्तच्छिष्यैः वेदास्ते शाखिनो भवन् अनेन प्रकारेण 21 शाखा ऋग्वेदस्य जाताः 100 शाखाः यजुर्वेदस्य 1000 शाखाः सामवेदस्य 9 च अथर्वणो जाताः एतासु शाखासु बह्व्यः शाखाः लुप्ताः जाताः सन्ति तथापि बह्व्यः वेदशाखाः इदानीमपि वर्तन्ते परन्तु अद्य तास्वपि शाखासु कतिपय एव शाखाः प्रतिवेदम् अध्ययनाध्यापन व्यवस्थायां प्रवर्तमानाः सन्ति वैदिक साहित्यस्य आन्तरिक स्वरूप संरचना मंत्र ब्राह्मण आरण्यक उपनिषद्भिश्च सिद्धा मन्यते वेदा हि यज्ञार्थमभिप्रवृत्ताः इति वाक्यं सामान्य रूपेण सर्वेषां वेदानां यज्ञ एव मुख्य विषय इति पुष्णाति परन्तु तद्व्याजेन वैदिक मंत्राणाम् आदि भौतिकम् आदि दैविकम् आध्यात्मिकं च व्याख्यानं यद् ब्राह्मणेषु आरण्यकेषु उपनिषत् साहित्ये च क्रमशः निरूपितमस्ति तस्यापि संकेतं ददाति अस्य कथनस्य अभिप्रायोऽयं नास्ति यत् ब्राह्मण भागे अध्यात्म विद्या नास्ति अथवा आरण्यकादि ग्रन्थेषु अन्ये विषयाः न सन्ति प्रत्युत अभिप्रायोऽयमस्ति यत् सामान्य वर्गीकरण दृष्ट्या वैषयिक वर्गीकरण दृष्ट्या वा एतेषु ब्राह्मणादि ग्रन्थेषु
कर्म कांड ज्ञान कांडयोः विषय वर्णन प्रसंगे इमे उपर्युक्ताः विषयाः अध्ययन काले प्राथम्येन आगच्छन्ति। इदानीं वैशिष्ट्यम् उच्यते वैदिक साहित्यस्य। कस्यचिदपि वस्तुनः यथा वयं जानीमः लोकोपयोगिताया आधिक्येन तस्य वस्तुनः वैशिष्ट्यम् अभिधीयते। मीमांसा दर्शने अस्यैव मन्ये प्रवृत्ति निमित्तम् अर्थवाद रूपमस्ति। अस्मादेव कारणात् यज्ञ संदर्भे तन्नियम निर्धारण औचित्य चर्चायां विधि मंत्र नाम ध्येय निषेधार्थवादाः इति वेद प्रकाराः प्रोक्ताः सन्ति। यथा अथ को वेद इति चेदुच्यते अपौरुषेयं वाक्यं वेदः स च विधि मंत्र नाम ध्येय निषेधार्थवाद भेदात् पंचविधः। अर्थवादः यज्ञोपयोगिनः पदार्थस्य विधिवाक्यं पोषयितुं प्रशंसां विधत्ते, तद्विपरीतस्य निन्दां करोति। यथा यज्ञस्तम्भस्य अभ्यञ्जन प्रसंगे तैलेन घृतेन च अभ्यञ्जने प्राप्ते घृतेनैव अभ्यञ्जनं विधेयमिति आयुर्वै घृतं तेजो वै घृतम् इति वाक्य समर्थन रूप प्रशंसनेन घृतेनैव अभ्यञ्जनं विधेयम् इति नियम्यते। तथा च बर्हिषि रजतं न देयम् इति रजत दानस्य यज्ञे निषेध प्रवृत्तेः समर्थनार्थम् उच्यते। यत् यः यज्ञे रजतं दान रूपेण ददाति स जीवने रोदिति इति। अतः अस्य निंदा अर्थवादेन विधीयते। एतदेव वैशिष्ट्याख्यापने मूलं कारणं मन्यते। अतः अत्र स्वाध्यायोऽध्येतव्यः अर्थात् स्ववंश परंपरानुसारं स्वभाष्यं मूलवेदो अध्येतव्यः इति कर्तव्यं सर्वेषां भारतीयानां कृते विधिवाक्येन बोध्यते। एष विधिः मन्ये राष्ट्रीय शैक्षणिक धर्म निर्धारणवत् वर्तते सर्वेषां यूनां कृते। अर्थात् भारते सर्वैः जनैः आत्मनि राष्ट्रीय शैक्षणिक संस्कार स्थापन दृष्ट्या वेदाध्ययनं विधेयम् इति सूच्यते। अनया एतदपि सूच्यते यत् बाल्यावस्थायां सर्वप्रथमं वेदस्य अध्ययनं विधेयम्, ततश्च अन्येषां कला विज्ञानादि विषयाणां जीविकोपार्जन व्यवसाय दृष्ट्या अध्ययनं विधेयम्, येन सर्वेषु व्यवसायेषु वेदाध्ययन संस्कारात् शुचिता आपद्येत। अस्य नियमस्य इदानीमपि क्वचित्कं पालनं महतां जनानां विशेषरूपेण दक्षिण भारतीये समाजे भवति। ते प्रायशो युवानः वेदम् अधीत्यैव अन्य सर्वकार सेवासु व्यापृताः भवन्ति। अनेन कारणेन तेषां प्रज्ञा रचनात्मिका मनीषा च सूच्यग्रवत् विषय ग्रहण धारणयोः तीक्ष्णा च भवति। अतएव भारतीय ग्रामीण संस्कृति परंपरायां यज्ञोपवीत संस्कारानुष्ठानावसरे उपनीत भटोः वेदाध्ययनार्थं काशीं प्रति प्रस्थानस्य अभिनयो क्षणं नाट्यते। अतः एषा वेद संस्कार विशिष्टा अस्माकं भारतीया संस्कृतिः काले काले महतो जनान् जनयति भारतीय धरायाम्। तस्मादस्य वेदस्यास्ति राष्ट्रीयं महत्त्वम्। अतएव रामकृष्णादय अवतारिणः पुरुषाः अपि सर्वप्रथमं स्वस्वगुरोः वेदाध्ययनं कृतवन्तः अस्मान् शिक्षयितुमेव। ऐतिहासिकं महत्त्वम्। केचन पूर्वपाश्चात्य साहित्य समीक्षकाः वेदेषु इतिहासो नास्ति इति कथयन्तः अस्माकं सांस्कृतिक पूर्वजेषु अज्ञानतायाः आक्षेपं चिकीर्षन्ति, परन्तु ते न जानन्ति यत् वयं भारतीयाः प्रतिदिनमेव
संपूर्णस्य विश्वसृष्टेः ऐतिह्यं संध्याकालिक संकल्प एव पठामः। यथा ओम विष्णुराज्ञया से प्रवर्तमानस्य द्वितीय परार्धे इत्यादि। अस्मादेव कारणात् उक्तम् इतिहास पुराणाभ्यां वेदं समुपबृंहयेत् इति। एतत् अवधेयमस्ति यत् वेदगताम् ऐतिहासिक पौराणिकान् विषयान् उपगृह्य एव वेदार्थ रूपेण पुराणानि धर्मशास्त्राणि च प्रणीतानि सन्ति। अतएव पुराणेषु स्थले स्थले वेदार्थ रूपस्य पुराणवृत्तस्य वर्णनम् अवलोक्यते। उक्तं च पद्मपुराणे वेदेभ्यः उद्धृत्य समस्त धर्मान् योऽयं पुराणेषु जगाद देवः व्यासस्वरूपेण जगद्धिताय वन्दे तमेनं कमलासनस्थम्। तथा च देवी भागवते शृणोति वा स्तोत्रमिदं मदीयं भक्त्या त्रिकालं सततं नरो यः विमुक्त दुःखः स भवेत् सुखी च वेदोक्तमेतं ननु वेदतुल्यम्। अनेन प्रकारेण एतत् स्पष्टं भवति यदस्ति स्वाभाविकः सम्बन्धः पुराणेतिहासयोः वेदैः सह। बहवो वृत्तान्ताः बहूनि च देवता नामानि वैदिक दर्शन तत्वानि वेद विज्ञान तत्वानि च पुराणादि धर्मशास्त्रेषु अविरोध रूपेण यथावत् वर्णितानि सन्ति। ऋषि वसिष्ठस्य भरद्वाजस्य विश्वामित्रस्य च वैदिक ऋषीणां साक्षात् सम्बन्धः रामायणादि धर्मग्रन्थानां वृत्तान्तैः सह दृश्यते। तस्मात् स्पष्टमेतद् भवति यत् वैदिक साहित्यस्य अध्ययन माध्यमेन विश्वस्य इतिहासस्य अध्ययने प्राचीन आधुनिक भारतीय इतिहासाध्ययने च बृहत् सौविध्यम् उपजायते। विश्व सृष्टि विचार संदर्भे चाप्यस्य श्रुतिवाङ्मयस्य अतिशयं वैशिष्ट्यम् अंगीक्रियते। इदानीं सांस्कृतिकं महत्त्वं किञ्चित् अत्र प्रतिपाद्यते। कस्यचिदपि राष्ट्रस्य तत्रस्थानां परंपरा प्राप्तानां अति प्राचीन ग्रंथेषु निरूपितानां जीवन दर्शन तत्वानां सामाजिक मानव मूल्यानां च अभ्यास कारणात् यन्नागरिकेषु संस्कारः जीवन पद्धतिश्च दृश्यते सैव तत्रस्था प्रायोगिक संस्कृति रुच्यते सैव च राष्ट्रीया संस्कृतिरपि मन्यते। भारतीय संस्कृतिः वैदिक विचार प्रधान, वैदिक दर्शन प्रधान, वैदिक कर्म प्रधान, वैदिक ऋषीणां विहिताचार संस्कार संभरिता च मन्यते। तस्मादस्य वैदिक साहित्यस्य विद्यते सांस्कृतिकं महत्त्वमपि। न केवलं भारतीय सांस्कृतिकं महत्त्वमेवास्ति वैदिक वाङ्मयस्य, प्रत्युत विश्व संस्कृति ज्ञानाय अपि अस्य वैदिक साहित्यस्य महत्त्वं विद्यते। उदाहरणार्थं मॉरिस विंटरनित्सस्य भावना अत्र विचारणीया अस्ति। सा कथयति, if we want to learn to understand the beginning of our own culture of the oldest Indo-Germanic culture, then we must go to India, where the oldest literature of an Indo-Germanic folk is preserved. अनेन प्रकारेण वैदिक वाङ्मयस्य विश्वेतिहासस्य अध्ययन दृष्ट्या विश्व सांस्कृतिक शोध दृष्ट्या चापि महत्त्वं सिद्धमस्ति। अनेनैव प्रकारेण इंडो इरानियन संस्कृतेः अध्ययनार्थम् अपि अस्य महत्त्वं विद्यते। भारते आधुनिक विषयक शोध दृष्ट्या वेदस्य महत्त्वम् एषा जिज्ञासा अस्माकं छात्रेषु भवितुम् अर्हति, यत् वास्तविक रूपेण एतत् सर्वं विश्लिष्टं यत् वैदिक साहित्यस्य प्राचीनं गौरवं वर्तते एवं उपर्युक्तेषु विषयेषु अस्माकं वैदिक साहित्यस्य महत्त्वं तु अस्माभिः अनुभूयते। परन्तु आधुनिकाः ये छात्राः
पठमानाः वर्तन्ते, पठन्तः सन्ति विभिन्नेषु विश्वविद्यालयेषु। तेषां समक्षम् एषः प्रश्नः समुदेति यत् वास्तविकरूपेण आधुनिकदृष्ट्या अस्य वैदिकवाङ्मयस्य किमस्ति महत्त्वम् इति अस्माभिः ज्ञातुम् अस्माभिः यावत्पर्यन्तं ज्ञातं न भवति तावत् पर्यन्तम् अस्य वैदिकवाङ्मयस्य महत्त्वस्य विषये स्पष्टीकरणं न भवितुम् अर्हति इति अभिलक्ष्य इदानीं भारते आधुनिकविषयकशोधदृष्ट्या वेदस्य महत्त्वं किमस्ति इति यत्र प्रतिपादनं किमपि विधीयते। सामान्यज्ञानाभावात् भारतीयसमाजे प्रायशः प्रसारः अयमस्ति यत् वेदः केवलं कर्मकाण्डविषयकमेव साहित्यम् अस्ति इति। प्रायशः नगरेषु एवं आधुनिकविश्वविद्यालयेषु तु एतत् नोच्यते, परन्तु प्रायशः यदा वयं ग्रामीण क्षेत्रे गच्छामः तदा प्रायशः जनाः कथयन्ति यत् वेदस्य वैदिकसाहित्यस्य च प्रयोजनं केवलं कर्मकाण्ड विषयकमेव अस्ति। अतः मम बटुः, मम बालकः, मम पुत्रः वेदम् अधीत्य किं करिष्यति, केवलं पूजा पाठमेव करिष्यति एवं तदतिरिच्य किमपि तस्य समक्षं भविष्यं न तिष्ठति इति बारं ते आक्षिपन्ति। अतः तत् संदर्भे एव किमपि मया स्पष्टीक्रियते। सामान्य ज्ञानाभावात् भारतीय समाजे प्रायशः प्रसारः अयमस्ति यद् वेदः केवलं कर्मकाण्ड विषयकमेव साहित्यम् अस्ति। परन्तु यदा यदा इतिहास भूगोल दर्शन समाज शास्त्राध्ययनरताः भारतीयाः वैदेशिकाश्च छात्राः स्वस्वविषये उत्कृष्टम् अध्ययनं कर्तुं प्रवृत्ताः भवन्ति, तदा तदा वैदिक साहित्यस्य सन्दर्भे तेषु सामान्य वैदिक अवधारणा विषये जिज्ञासा उत्पद्यते। उदाहरणार्थं यदि कश्चित् छात्रः समाजशास्त्रं दर्शनशास्त्रं वा गृहीत्वा मुख्य विषयरूपेण स्नातक अनुस्नातक कक्षयोः अध्ययनाय प्रविशति तदा प्रथम पाठरूपेणैव निर्धारित ग्रन्थे वैदिक समाजस्य इतिहास विषये चिन्तनं तस्य समक्षम् आगच्छति। तथैव भूगोल विषयेपि रसायन भौतिकादि विषयेष्वपि तथैव भवति अध्ययनाय। एतस्य तात्पर्यमिदं वर्तते यत् स्नातक अथवा स्नातकोत्तर कक्षयोः छात्राः यदा गच्छन्ति तदा एकं प्रश्नपत्रं भवति इतिहासस्य। भवतु नाम रसायनशास्त्र विभागीयः स्यात्, भौतिक विज्ञान शास्त्रीयो वा स्यात्, तत्र सर्वत्रैव ऐतिह्यं तु अध्येयं भवत्येव। तस्मिन् सन्दर्भे अस्माकं भारतीय छात्राणां समक्षम् एषः विषयः आपतति यत् भारतीय संस्कृतौ पूर्वं रसायन विज्ञानस्य अवस्था कीदृशी आसीत्, भौतिक विज्ञानस्य च अवस्था कीदृशी आसीत्। अतः एतत् सर्वं विश्लेषणम् आवश्यकं तस्मिन् काले भवति। ततः पूर्वं नावधार्यते वैदिक साहित्यस्य महत्त्वम् इति महान् दुःखस्य विषयः वर्तते। अतः एतत् सर्वं न स्यात् अग्रे काचित् एषा समस्या न आगच्छेत्, तदर्थम् अस्माकं भारतीय छात्रैः वेदाध्ययनं विधेयमेव। अतएव तथैव भूगोलादि विषयेपि अतः वैदिक वाङ्मयस्य महत्त्वम् आधुनिक विषय ज्ञानाय अपि सिद्धं मन्यते। इदानीं भाषा वैज्ञानिकं महत्त्वम् एतत् सर्वम् आधुनिक सन्दर्भे किमस्ति वैदिक साहित्यस्य महत्त्वम् इति विचारयन् अहं ब्रवीमि। अतएव भाषा वैज्ञानिकं महत्त्वम् अस्य वैदिक साहित्यस्य किमस्ति इति अस्मिन् किमपि मया विचार्यते। एतत् अवधेयमस्ति यत् आधुनिके भाषा विज्ञाने शब्दोत्पत्ति, शब्दोच्चारणम् एवं च अन्ये शब्दव्यापाराः, अर्थव्यापाराः, भाषा परिवर्तनादि नियमाः निबद्धाः भवन्ति। तत्र वैदिक साहित्यस्य महतीं भूमिकां वैदिक साहित्यं महतीं भूमिकां निर्वहति। शब्दोत्पत्ति इत्यादि विषये यथा उक्तं
बृहस्पते प्रथमं वाचो अग्रं यत्प्रेरत नामधेयं दधानः यदेषां श्रेष्ठं यदरिप्रमासीत् प्रेरणा तदेषां नीतं गुहाविः यज्ञेन वाचः पदवीयमायन् तामन्विन्नन् ऋषिषु प्रविष्टाम् तामावृत्या व्यदधुः पुरुत्रा तां सप्तरेभा अभिसन्नवन्ते अनयोः मन्त्रयोः भाष्योत्पत्तेः अर्थविज्ञानदृष्ट्या च आधुनिक भाषा विज्ञाने बृहन् महत्त्वम् अङ्गीकृतमस्ति। अस्मादेव कारणात् डॉक्टर पी.डी. गुणे महोदयः स्वकीय तुलनात्मक भाषा विज्ञान इति ग्रन्थारम्भे उपयुक्ताभ्यां मंत्राभ्यां सह अन्येषामपि वैदिक मंत्राणाम् उल्लेखं कृतवान् वर्तते। वेदालोके भारतीय भाषा विज्ञान क्षेत्रे बहूनि कार्याणि शोधात्मकानि जातानि सन्ति। यथा डॉक्टर रामदेव त्रिपाठिनः भाषा विज्ञान की परंपरा और पाणिनि तथा डॉक्टर विजय शंकर पांडेयस्य वैदिक ध्वनि विज्ञान इति तथैव अन्यान्यपि विदुषां कार्याणि वेदान् आश्रित्य विहितानि सन्ति। अत्रोल्लेखनीयमस्ति यत् केवलं पञ्चविधात्मकं निरुक्तमेव आधुनिक भाषा विज्ञानस्य बहून् विषयान् आत्मसात् करोति। तदतिरिच्य प्रातिशाख्य शिक्षादि ग्रन्थाः अपि भाषा विज्ञान दृष्ट्या महत्त्वम् आवहन्ति। एतत् सर्वम् अतिरिच्य वेदानां महत्त्वं प्रशासनिक परीक्षा प्राध्यापक पात्रता परीक्षा दृष्ट्यापि महत्त्वं मन्यते। प्रायशः एषः अपि भ्रमः वर्तते अस्माकं छात्रेषु यत् संस्कृतम् अधीत्य वयं तावत् जिलाधीशः न भवितुम् अर्हामः एवं प्रशासन कर्मणि गन्तुं न अर्हामः इति प्रायशः इदानीम् आधुनिके युगे सर्वे विज्ञाः जाताः प्रायशः युवानः सन्ति। तथापि केचन ग्रामीणाः छात्राः युवानः अनेन विषयेण परिचिताः न भवन्ति न सन्ति। एतदर्थं पुनरेव अत्र मम व्याख्यान माध्यमेन एतत् उच्यते यत् प्रशासनिक परीक्षा प्राध्यापक पात्रता परीक्षा दृष्ट्या भी अस्य वैदिक वाङ्मयस्य महत्त्वं विद्यते। तत्र सर्वत्रैव प्रतियोगिता परीक्षासु वेद सम्बद्धाः प्रश्नाः अवश्यमेव समाधेयाः भवन्ति। पठन्तु नाम अत्र भवन्तः इतिहासं, पठन्तु नाम रसायनशास्त्रं, पठन्तु नाम अन्यदपि विषयं, परन्तु यदा तत्र सिविल परीक्षायां गमिष्यन्ति परीक्षार्थं परीक्षादानार्थं तदा अवश्यमेव जीके जीएस इति पत्रयोः प्रश्नाः समाधेयाः भविष्यन्ति। तत्र तावत् आवश्यकरूपेण भारतीय संस्कृति संदर्भे वैदिक शास्त्रस्य उल्लेखो भवति एवं सर्वैः भारतीय छात्रैः एतत् वैदिक साहित्यम् अत्यन्तमेव अध्येयं भवति। अतएव पूर्व काचित् समस्या अस्माकं छात्राणां समक्षं न आगच्छेत् एतदर्थम् अहं ब्रवीमि यत् तस्मिन् क्षेत्रे अस्य अस्माकं वैदिक वाङ्मयस्य महत् उपकारकं महत्त्वं वर्तते। अतः तत्रापि वेदसम्बद्धाः प्रश्नाः अवश्यमेव समाधेयाः भवन्ति। अतः वैदिक साहित्यस्य महत्त्वम् अत्यन्तमेव अधिकम् अस्माभिः अनुभूयते। तदतिरिच्य पर्यावरण संरक्षणाय प्रायोगिकः पक्षः वैदिक साहित्ये भूयान् अवलोक्यते। यज्ञानाम् अनुष्ठान संदर्भे यावती क्रिया भवति सर्वा पर्यावरण दृष्ट्या महत्त्वम् आवहति। पंचभूतानां शुद्धये वैदिक मंत्राः वैदिक क्रियादयश्च उपयुक्ताः सन्तीति इदानीम् अनुभूयते जनैः कोरोना कारणात्। वैदिक काले गुरुकुलाध्ययनशालाः प्रायशः अरण्येष्वेव भवन्ति स्म। तत्रैव अन्येपि आरण्यकाः पशवो भवन्ति स्म निवसन्ति स्म च। तैः सह अध्ययनशीलाः
भटवोऽपि निवसन्ति स्म गुरुः सः। अस्मात् कारणात् उभयोः समाजयोर्मध्ये मैत्री भावो जायते स्म। यस्य उदाहरणं वयं कालिदासस्य अभिज्ञानशाकुन्तले प्राप्नुमः। यदा शकुन्तला स्वपतिगृहं जिगमिषति तदा मृगशावकाः तस्याः स्नेहवशात् मार्गावरोधं कुर्वन्ति। अनेन संस्कारेण जनाः प्रायशः अहिंसकाः, सात्विकाः, अन्यान् जीवान् प्रति दयावन्तो भवन्ति स्म। तत्परिणामस्वरूपं सहास्तित्वस्य अर्थात् कोएक्सिस्टेंस इत्यस्य भावना समाजे दृश्यते स्म। अतः अस्माकं वैदिक साहित्यम् अत्यन्तमेव उपादेयं महत्वपूर्णं च वर्तते। न केवलं तावत् शिक्षा क्षेत्रे एव, अस्माकं व्यवहारिक क्षेत्रेपि, व्यवहारिक जीवनेपि अस्य वैदिक वाङ्मयस्य अत्यन्तमेव महत्वं वर्तते। एतद् एव उक्त्वा अहं विरमामि। जयतु संस्कृतम्।